श्री गुरुभ्यो नमः। सर्वेभ्यो नमो नमः। पूर्णता गौरवाय इति ध्येयवाक्यं मनसि निधाय श्री सोमनाथ संस्कृत विश्वविद्यालयः संस्कृतस्य प्रचाराय प्रसाराय च संस्कृतवाङ्मये विभिन्नेषु शास्त्रेषु निहितानां तत्त्वानां ज्ञानराशेश्च संक्रमणाय विभिन्नानां प्रकल्पानाम् आयोजनं करोति। तेषु एव प्रकल्पेषु कश्चन अन्यतमः प्रकल्पः वर्तते शास्त्रपरिचयप्रकल्पः। अमुस्मिन् शास्त्रपरिचयप्रकल्पे अहं जानकीशरण आचार्यः श्री सोमनाथ संस्कृत विश्वविद्यालयस्य दर्शनविभागे सहायकाचार्यः अद्य भवतां पुरतः सांख्यदर्शनस्य परिचयं प्रस्तौमि। अद्य अस्माकं सांख्यदर्शनस्य परिचयप्रकल्पे ये विचारबिन्दवः वर्तन्ते, यत्र अस्माभिः अद्य सांख्यदर्शनस्य परिचयक्रमे चर्चा विधीयते, तत्र सांख्यशब्दस्य कः अर्थः वर्तते, सांख्यदर्शनस्य प्राचीनता कथमस्ति, सांख्यदर्शनस्य प्रमुखाः आचार्याः के सन्ति, सांख्यदर्शनस्य प्रमुखाः ग्रन्थाः के सन्ति, सांख्यदर्शनस्य विषयवस्तु किम् अस्ति, नाम प्रतिपाद्य विषयः कः वर्तते, सांख्यदर्शनसम्मतानि तत्त्वानि कति वर्तन्ते, प्रमाणानि च कति वर्तन्ते, सांख्यदर्शनस्य कार्यकारणभावः सम्बन्धः कीदृशः वर्तते, तत्र यः सत्कार्यवादः सिद्धान्तः वर्तते तस्य सत्कार्यवादसिद्धान्तस्य विचारः क्रियते। एवमेव त्रिगुणात्मिकायाः प्रकृतेः इति यत् स्वरूपम् उच्यते, तत्र गुणत्रयनिरूपणमपि अस्मिन् पाठे अस्माभिः विचार्यते। एवमेव प्रकृतिपुरुषयोः यः संयोगः भवति, येन च अस्य सर्गस्य उत्पत्तिर्जायते, तद्विषये अपि अस्माभिः सांख्यदर्शनरीत्या सृष्टिप्रक्रिया कथं भवति, अथ च सांख्यदर्शनरीत्या कैवल्यप्राप्तिः कथं भवति, एते विषया अस्माभिः अद्य अमुस्मिन् शास्त्रपरिचयप्रकल्पस्य अमुस्मिन् पाठे अस्माभिः इमे बिन्दवः विचार्यन्ते। अतः सर्वादौ अस्माकं मनसि प्रश्नः भवति, यत् सांख्यदर्शनम् इति यत् पदम् उच्यते, तर्हि सांख्यदर्शनमत्र दर्शनम् इति पदस्य कः अर्थः? भवन्तः जानन्ति एव यत् दर्शनं नाम दृश्यते, साक्षात् क्रियते वस्तुतत्त्वम् अनेन इति दर्शनं। नाम येन साधनेन परमात्मनः साक्षात्कारः भवति, यत् परमं तत्त्वं वर्तते, यथार्थतत्त्वं वर्तते, तस्य यथार्थतत्त्वस्य परमात्मनः साक्षात्कारः भवति, यथार्थज्ञानं येन साधनेन भवति तत् साधनं भवति दर्शनम्। अतः एतेषु दर्शनेषु भारतीयपरम्परायां षड् आस्तिकदर्शनानि सन्ति। न्यायः, वैशेषिकं, सांख्यं, योगः, पूर्वमीमांसा, उत्तरमीमांसा च। अमीषु षट्सु दर्शनेषु सांख्यदर्शनम् अत्यन्तं प्राचीनं वर्तते। तर्हि सांख्यम् इति पदस्य कः अर्थः वर्तते इति विचारे सति अत्र सांख्यम् इति पदस्य व्युत्पत्तिद्वयं वक्तुं शक्यते। प्रथमा व्युत्पत्तिस्तु दृशिर्प्रेक्षणे इति धातोः दर्शनम् इति पदस्य निष्पत्तिः भवति। अनन्तरं सांख्यम् इति पदस्य व्युत्पत्तिस्तु सम इति उपसर्गपूर्वक ख्या प्रकथने इति धातोः यदा अङ् इति प्रत्यय कृते सति किञ्च स्त्रीविवक्षायां टाप् इति प्रत्ययेन संख्या इति शब्दः आदौ निष्पद्यते। ततः तस्येदम् इति सूत्रेण अण् प्रत्यये कृते सति सांख्यम् इति पदं निष्पद्यते। नाम यस्मिन् दर्शने संख्यायाः प्राधान्यं वर्तते तद्दर्शनं सांख्यम् इति प्रथमा व्युत्पत्तिः अस्माभिः सांख्यम् इति पदस्य वक्तुं शक्यते। द्वितीया च व्युत्पत्तिः एवम् उच्यते विद्वद्भिः यत् सम् इति उपसर्गपूर्वकं चक्षिं व्यक्ते स्पष्टीकरणे च इति धातोः अण् प्रत्यये कृते सति सांख्यम् इति पदं निष्पद्यते। तर्हि एवं रूपेण
द्वाभ्यां धातुभ्यां निष्पन्नः अयं सांख्यशब्दः कम् अर्थम् अभिव्यनक्ति इति विचारे सति सांख्यम् इति पदस्य अर्थः भवति सम्यक् ख्यानं। सम्यक् नाम यथार्थं, ख्यानं नाम ज्ञानं, नाम यत् सम्यक् ज्ञानमस्ति, यथार्थज्ञानमस्ति, तज्ज्ञानं सांख्यम् इति उच्यते। एतद् यद् यथार्थं ज्ञानम् अथवा सम्यक् ज्ञानं वर्तते, एतदेव सांख्यदर्शने प्रकृतिपुरुषविवेकः, विवेकख्यातिः, विवेकबुद्धिः, सत्त्वपुरुषान्यताप्रत्ययः अथवा सत्त्वपुरुष अन्यताख्यातिः इत्यादिभिः विविधैः शब्दैः व्यपदिश्यते। नाम येन प्रकृतिपुरुषयोः विवेकज्ञानं भवति तद् सांख्यं नाम सम्यक् ज्ञानम् अस्ति। एवं रूपेण सांख्यशब्दस्य व्युत्पत्तिद्वयम् अस्माभिः अत्र दृष्टं वर्तते। अमरकोशकारः संख्या चर्चा विचारणा इति श्लोकेन अत्र संख्या शब्देन तत्र सः चर्चा अथवा विचारणा अमुस्मिन् अर्थे अपि संख्या इति पदस्य प्रयोगं करोति। संख्या इति पदेन पुनः सांख्यम् इति पदं निष्पद्येते, तत् प्राग् अस्माभिः ज्ञातं वर्तते। एवमेव संस्कृतवाङ्मये एतत् प्रसिद्धमपि वर्तते, संख्यावान् पंडितः कविः। नाम ज्ञानं पंडितः अथवा ज्ञानम् इत्यस्मिन् अर्थेपि संख्या शब्दस्य प्रयोगः भवति। संख्या शब्देन पुनः अस्माभिः तस्येदमिति सूत्रेण अण्प्रत्ययः कृते सति सांख्यमिति पदस्य निष्पत्तिः कर्तुं शक्यते। अतः अत्र संख्या इति पदस्य पुनः पुनः प्रयोगः भवति सांख्य इति पदे। अत्र किं स्वारस्यं वर्तते, तात्पर्यं किं वर्तते, तर्हि अत्र एवं वक्तुं शक्यते यत् अस्मिन् शास्त्रे नाम सांख्यदर्शने 25 तत्त्वानां विवेकज्ञानेन कैवल्यस्य प्राप्तिः भवति, अर्थात् मोक्षस्य प्राप्तिः भवति इति प्रतिपादितं वर्तते। अस्मिन् शास्त्रे 25 तत्त्वानां प्राधान्यं वर्तते। अतः केषाञ्चन विदुषाम् इदं कथनम् अस्ति यत् सांख्यशब्दस्य निष्पत्तिः एवं संख्याशब्दात् भवति। ते एवं तत्र वदन्ति यद् संख्यायन्ते नाम गण्यन्ते तत्त्वानि यस्मिन् तत् सांख्यम् इति। अतः संख्यायाः वर्णनं यत्र क्रियते तत् सांख्यम् इति महाभारतेऽपि उक्तं वर्तते। तद्वयं पश्यामः। तत्र अस्ति कश्चन श्लोकः, संख्यां प्रकुर्वते चैव प्रकृतिं च प्रचक्षते तत्त्वानि च 24 तेन सांख्याः प्रकीर्तिताः। नाम संख्यां प्रकुर्वते चैव प्रकृतिं च प्रचक्षते, यत्र प्रकृत्या सह 24 तत्त्वानि यत्र विचार्यन्ते, यत्र नाम यस्मिन् शास्त्रे यस्मिन् दर्शने विचार्यन्ते तद्दर्शनमस्ति सांख्यदर्शनम्। अतः सम्यक् ख्यानं नाम सम्यक् ज्ञानं प्रकृतिपुरुषयोः विवेकज्ञानं यस्मिन् दर्शने विचार्यते तद्दर्शनमस्ति सांख्यदर्शनम्। एवं रूपेण अस्माभिः सांख्यदर्शनस्य उत्पत्तिः दृष्टा वर्तते। इदानीं वयं विचारयामः एतत् सांख्यदर्शनं कियत् प्राचीनं वर्तते। तर्हि बहूनां विदुषाम् इदम् अभिमतं वर्तते यत् इदं सांख्यदर्शनम् अतिप्राचीनं वर्तते। सन्ति अत्र बहूनि प्रमाणानि अपि सन्ति। यथा मुण्डकोपनिषदि कश्चन मन्त्रः प्राप्यते, यथा द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषश्वजाते तयोरन्यः पिप्पलं स्वादुवत्ति शनन्योऽभिचाकशीति। अत्र द्वयोः पक्षिणोः काचित् चर्चा वर्तते। नाम तत्त्वद्वयस्य अत्र पक्षी इति रूपकमाध्यमेन तत्त्वद्वयस्य चर्चा कृता वर्तते। सांख्यदर्शनेऽपि तत्त्वद्वयं शाश्वतिकं स्वीक्रियते, एकः पुरुषः एका च प्रकृतिः। अतः प्रकृतिः पुरुषश्च एतद् तत्त्वद्वयं सांख्यदर्शने नित्यं वर्तते। अतः अत्र अस्मिन् मुण्डकोपनिषदः मन्त्रे अत्र
तत्त्वद्वयमाध्यमेन साङ्ख्यदर्शनस्य यत् नित्यतत्त्वद्वयं वर्तते तस्य चर्चा कृता वर्तते इति केषाञ्चन विदुषाम् अभिमतं वर्तते। एवमेव बृहदारण्यकोपनिषदि अपि असङ्गो ह्यं पुरुषः इति श्रुतिवाक्यम् उपलभ्यते। अत्र असङ्गः हि अयं पुरुषः, अयं यः पुरुषः वर्तते सः असङ्गः वर्तते, नाम सः अकर्ता वर्तते, निर्लेपः वर्तते। सांख्यदर्शने अपि यः पुरुषः वर्तते सः पुरुषः पुष्करपलाशवत् निर्लेपः स्वीकृतः वर्तते, अतः अत्रापि किञ्चित् साम्यं वर्तते। एवमेव सदैव सौम्यदमग्रासीदेकमेवाद्वितीयम् इति चान्दोग्योपनिषदि अत्र कार्यस्य उत्पत्तेः प्राक् यत् कार्यं वर्तते तद् स्वकारणे सद्रूपेण एव तिष्ठति इति अत्र अस्य मन्त्रस्य तात्पर्यं वर्तते। इदं च तात्पर्यं सांख्यदर्शनस्य अभिप्रैतः यः सत्कार्यवादः वर्तते तं सत्कार्यवादमत्र प्रस्तौति। तस्मात् अत्रापि सांख्यदर्शनस्य अस्ति कश्चन सन्दर्भः। एवमेव यथा सौम्यकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् न वाचारम्भणं विकारो नामधेयं मृतिकेत्येव सत्यम् इत्यादिभिः श्रुतिभिः अत्र प्रकृतिसकाशात् नानाविधानि कार्याणि उत्पद्यन्ते, एकस्मादेव कारणात् बहुविधानि कारणानि उत्पद्यन्ते इति अत्र यः अर्थः उक्तः वर्तते सांख्यदर्शने अपि तथैव स्वीक्रियते। एवमेव सांख्यदर्शने गुणत्रयं स्वीक्रियते, सत्त्वगुणः, रजोगुणः, तमोगुणश्च। तदपि अत्र श्वेताश्वेतरोपनिषदि कश्चन मन्त्रः उपलभ्यते, तत्र अस्माभिः गुणत्रयस्य स्वरूपं द्रष्टुं शक्यते। गुणत्रयस्य किञ्च त्रिगुणात्मिका या प्रकृतिः वर्तते सर्वकार्याणां कारणं, तस्याः प्रकृतेः नाम अजा इति पदेन या विपदिश्यमाना वर्तते तस्याः प्रकृतेः अपि अत्र अस्माभिः वर्णनं प्राप्तुं शक्यते। अजामेकां लोहितशुक्लकृष्णां बहुभिः प्रजाः सृजमानाः स्वरूपाः अजो ह्येको जुषमाणोऽनुशेते जहात्येनां भुक्तभोगामजोऽन्यः इत्यादि मन्त्रैः। एवमेव गीतायामपि सांख्यदर्शनस्य बहवः सन्दर्भाः अस्माभिः प्राप्यन्ते। एवं रूपेण अस्माभिः एतद् ज्ञातुं शक्यते यत् इदं यद् सांख्यदर्शनमस्ति इदम् अत्यन्तं प्राचीनं वर्तते। वेदेषु, उपनिषत्सु, गीतायाम् इतरत्र च एतस्य सांख्यदर्शनस्य सन्दर्भाः प्राप्यन्ते। इदानीं वयं विचारयामः एतस्य सांख्यदर्शनस्य के आचार्याः सन्ति, सांख्यदर्शने आचार्यपरम्परा कथं वर्तते। तर्हि अत्र एवं वक्तुं शक्यते यत् सांख्यदर्शनस्य आदिमः आचार्यः वर्तते कपिलमुनिः। यतोहि कपिलमुनिना सांख्यदर्शनस्य सूत्रमाध्यमेन प्रणयनं कृतं वर्तते। अतः श्रीमद्भागवतपुराणस्य अनुसारं कपिलमुनेः पितुः नाम कर्दमः, मातुः नाम च देवहूतिः आसीत्। अयं कपिलमुनिः भगवतः विष्णोः पञ्चमावतारः अस्ति इति स्वीक्रियते। अतः अमुस्मिन् काले भगवता कपिलेन सांख्यशास्त्रस्य उपदेशः स्वशिष्याय आसुरये कृतः आसीत्। एवं रूपेण महाभारते कपिलमुनेः विस्तृतरूपेण चर्चा प्राप्यते, किञ्च सांख्यदर्शनस्य तत्त्वानि अपि महाभारते प्राप्यन्ते। एवं रूपेण भगवान् कपिलः यः परमर्षिः वर्तते सः परमर्षि कपिलः सांख्यदर्शनस्य आदिमः आचार्यः वर्तते, येन सांख्यसूत्रं प्रणिनाय एतस्य सांख्यदर्शनस्य प्रसारः कृतः अस्ति। ततः परम् अस्ति आसुरिः। अयम् आसुरिमुनिः सांख्यदर्शनप्रणेतुः कपिलमुनेः शिष्यः आसीत् इति केचन आचार्याः वदन्ति। कश्चन ग्रन्थः वर्तते सांख्यदर्शने सांख्यकारिका। तस्याः सांख्यकारिकायाः एका टीका वर्तते जयमङ्गला, अपरा एका टीका वर्तते माठरवृत्ति। अतः जयमङ्गला टीकायां माठरवृत्ति टीकायां च आसुरिमुनेः कश्चन
कथाविशेषः प्राप्यते। तत्र आसुरिमुनिः परमर्षि कपिलमुनि सकाशात् सांख्यदर्शनस्य उपदेशं ज्ञानं प्राप्तवान् इति काचित् कथा प्राप्यते। यद्यपि अस्य आसुरिमुनेः न कश्चन ग्रन्थः इदानीम् उपलभ्यते, किन्तु इतरग्रन्थेषु केवलम् अस्य आचार्यस्य नाममात्रमेव उपलभ्यते। ततः परम् आचार्यः वर्तते सांख्यदर्शनस्य आचार्यपरम्परायां, तत्र नाम आगच्छति पञ्चशिखः। अयं यः पञ्चशिखः आचार्यः वर्तते, एतस्य विषये एवम् उच्यते यत् अयम् आचार्यः सांख्यदर्शनस्य प्रवर्तकः आचार्यकपिलस्य प्रशिष्यः आसीत्। नाम आसुरिमुनेः अयं शिष्यः वर्तते, अतः कपिलमुनेः अयं प्रशिष्यः आसीत्। अयमपि सांख्यदर्शनस्य अत्यन्तं प्रसिद्धः आचार्यः वर्तते। सांख्यपरम्परायाम् अयं षष्टितन्त्रः इति कश्चन ग्रन्थः वर्तते, तस्य ग्रन्थस्य कर्तृरूपेण स्वीक्रियते। महाभारते एका कथा प्राप्यते, तदनुसारेण कपिला नाम्ना एका ब्राह्मणी आसीत्, अतः तस्याः ब्राह्मण्याः दुग्धपानेन भरणपोषणेन च एतस्य कापिले इत्यपि नाम जातमासीत् इति महाभारते काचित् कथाविशेषः प्राप्यते। तत्र कश्चन श्लोकः वर्तते महाभारते, ब्राह्मणी कपिला नाम काचिदासीत् कुटुम्बिनी, तस्याः पुत्रत्वम् आगम्य स्त्रियः स पिबति स्तनौ, ततः स कापिलेयत्वं लेभे बुद्धिं च नैष्ठकीम् इति महाभारतस्य 12 पर्वणि इयं कथा प्राप्यते। अयमेव कापिलेयः अग्रे गत्वा पञ्चशिखः इति आचार्य नाम्ना विख्यातः जातः। तदपि महाभारते उक्तं वर्तते, पञ्चस्रोतसी निष्णातः पञ्चरात्रविशारदः पञ्चज्ञः पञ्चकृत पञ्चगुण पञ्चशिखः स्मृतः इति महाभारते पञ्चशिख आचार्यस्य विषये इयं कथा प्राप्यते। ततः परम् एते सांख्यदर्शनस्य अत्यन्तं प्रसिद्धः आचार्यः वर्तन्ते। ततः परम् इतोपि केचन आचार्याः सन्ति, यथा विन्ध्यवासी, जैगीषव्य, वार्षगण्य, देवलः, सनकादयः, ईश्वरकृष्णः, एते सर्वेपि सांख्यदर्शनस्य प्रसिद्धः आचार्याः वर्तन्ते। यद्यपि एतेषु आचार्येषु विन्ध्यवासी आचार्यादारभ्य ईश्वरकृष्णपर्यन्त आचार्येषु ईश्वरकृष्णस्य एव अत्यन्तं प्रसिद्धः ग्रन्थः सांख्यकारिका प्राप्यते। इतरेषाम् आचार्याणां ग्रन्थाः इदानीं नोपलभ्यन्ते, केवलं नाममात्रमेव तत्र तत्तद् ग्रन्थेषु प्राप्यते। अतः सांख्यदर्शनस्य इयम् आचार्यपरम्परा वर्तते। इदानीं वयं पश्यामः यत् सांख्यदर्शनस्य प्रमुखाः ग्रन्थाः के वर्तन्ते। तर्हि सांख्यदर्शनस्य सूत्रमाध्यमेन यः ग्रन्थः प्रणीतः आसीत्, सः ग्रन्थः वर्तते सांख्यसूत्राणि। नाम सांख्यसूत्राणि कपिलमुनि प्रणीतानि सांख्यसूत्राणि वर्तन्ते। एतेषु सांख्यसूत्रेषु 6 अध्यायाः वर्तन्ते, किञ्च प्रायः 27,500 अत्र सूत्राणि वर्तन्ते। एतस्य सांख्यसूत्रस्य बहूनि व्याख्यानानि अपि वर्तन्ते, नाम भाष्यकाराः अपि वर्तन्ते। तत्र प्रायः 4 भाष्यकाराः अत्यन्तं नाम्ना प्रसिद्धाः वर्तन्ते सांख्यसूत्रस्य। तत्र प्रथमः वर्तते यद्भाष्यं वर्तते व्याख्यानविशेषः, तदस्ति अनिरुद्धवृत्तिः अनिरुद्धाचार्यकृतेन। द्वितीयः वर्तते सांख्यवृत्तिसारः महादेवकृतः वर्तते अयं। तृतीयं यद् भाष्यं वर्तते तस्य नाम वर्तते तदत्यन्तं प्रसिद्धं वर्तते, विज्ञानभिक्षु कृतं वर्तते सांख्यप्रवचनभाष्यम्। एवमेव नागेशभट्टरचिता लघुसाङ्ख्यवृत्तिः अपि अत्र ग्रन्थरूपेण सांख्यसूत्रस्य व्याख्यारूपेण प्राप्यते।
एवमेव तत्त्वसमासः षष्टिग्रन्थः इत्यपि साङ्ख्यदर्शनस्य ग्रन्थविशेषाः एते वर्तन्ते इत्यपि अस्माभिः साङ्ख्यदर्शनस्य इतिहासपरम्परायां श्रूयते। परम् इमे ग्रन्थाः इदानीं यथास्वरूपं नोपलभ्यन्ते। एवमेव इतोपि केचन ग्रन्थाः वर्तन्ते येषां नामानि इदानीं प्राप्यन्ते। क्वचित् इदानीं केचन ग्रन्थाः प्राप्यन्ते, किन्तु बहूनां ग्रन्थानां नाममात्रमेव इदानीं श्रूयते। यथा साङ्ख्यतत्त्वविवेचनं, तत्त्वयाथार्थ्यदीपनं, सर्वोपकारिणी टीका, साङ्ख्यसूत्रविवरणं, क्रमदीपिका, तत्त्वसमाससूत्रवृत्तिः इत्यादि ग्रन्थाः तत्र सन्ति। एवमेव केचन स्वतन्त्राः ग्रन्थाः अपि वर्तन्ते, अथवा ईश्वरकृष्णविरचितसाङ्ख्यकारिकायाः उपरि विरचिताः ग्रन्थाः अपि प्राप्यन्ते। तत्र स्वतन्त्रग्रन्थेषु साङ्ख्यतत्त्वप्रदीपिका, साङ्ख्यतत्त्वप्रदीपः, तत्त्वमीमांसा, साङ्ख्यपरिभाषा, साङ्ख्यकारिका च इमे ग्रन्थाः इदानीम् अस्माकं सविधे प्राप्यन्ते। तत्र साङ्ख्यकारिका अयं ग्रन्थः सम्प्रति साङ्ख्यदर्शने अत्यन्तं समादृतः वर्तते। अत्यन्तं लघुभूतः अयं ग्रन्थः वर्तते, तथापि साङ्ख्यदर्शनस्य समग्रं परिचयं सिद्धान्तं च प्रतिपादयति अयं साङ्ख्यकारिका इत्याख्यः ग्रन्थः। साङ्ख्यकारिका ईश्वरकृष्णेन रचिता वर्तते। एतस्याः साङ्ख्यकारिकायाः अपराणि अपि बहूनि नामानि सन्ति, यथा सुवर्णसप्ततिः, आर्यासप्ततिः इत्यादीनि नामानि सन्ति। अत्र इयं या साङ्ख्यकारिका वर्तते सा आर्याछन्दसा विरचिता वर्तते। अत्र द्वासप्ततिकारिकाः वर्तन्ते। एवं रूपेण इयम् आर्याछन्दसा विरचिता द्वासप्ततिकारिका युक्ता साङ्ख्यकारिका साङ्ख्यदर्शनस्य सर्वेषामपि सिद्धान्तानाम् अत्यन्तं सरलतया गभीरतया च प्रतिपादनं करोति। अतः साङ्ख्यदर्शनस्य साहित्यपरम्परायाम् आचार्यपरम्परायाम् ईश्वरकृष्णविरचिता इयं साङ्ख्यकारिका अत्यन्तं समादृता वर्तते। एतस्याः साङ्ख्यकारिकायाः अपि बहूनि व्याख्यानानि इदानीं प्राप्यन्ते, यथा आचार्यमाठरकृत माठरवृत्तिः, युक्तिदीपिका इति व्याख्या प्राप्यते। एतस्याः व्याख्यायाः कर्तृविषये इदानीं विशेषः विवरणविशेषः न प्राप्यते। एवमेव गौडपादाचार्य कृतं गौडपादभाष्यमपि प्राप्यते। शङ्कराचार्यकृत जयमङ्गला टीका अपि प्राप्यते। नारायणतीर्थरचिता चन्द्रिका टीका अपि प्राप्यते। एवमेव परमार्थ मुनिरचितं सुवर्णसप्तशास्त्रम् इत्याख्यं व्याख्यानमपि प्राप्यते। अतः वाचस्पतिमिश्ररचितम् इदं साङ्ख्यकौमुदी व्याख्यानम् अत्यन्तं साङ्ख्यकारिकायाः समादृतं व्याख्यानं वर्तते। साङ्ख्यतत्त्वकौमुद्याः एतस्याः कियत् वैशिष्ट्यं वर्तते एतद् एवमपि ऊहितुं शक्यते यद् साङ्ख्यतत्त्वकौमुद्याः उपरि प्रायः 11 अधिकानि व्याख्यानानि इदानीं समुपलभ्यन्ते। अतः एतादृशं साङ्ख्यतत्त्वकौमुदी नामकं यद् व्याख्यानं वर्तते साङ्ख्यकारिकायाः स सम्प्रति विद्वत्समाजे अत्यन्तं समादृतं वर्तते। इदानीं वयं पश्यामः साङ्ख्यदर्शनस्य सिद्धान्ताः के वर्तन्ते, साङ्ख्यदर्शनस्य विषयवस्तु किम् अस्ति। तर्हि साङ्ख्यदर्शनस्य मुख्यः प्रतिपाद्यः विषयः वर्तते दुःखानाम् आत्यन्तिकी निवृत्तिः। एतस्य दुःखत्रयस्य आत्यन्तिकी निवृत्तिः कथं भवति? तर्हि आत्यन्तिकी निवृत्तिः भवति प्रकृतिपुरुषयोः विवेकज्ञानेन। साङ्ख्यदर्शनस्य यः साङ्ख्यकारिका ग्रन्थः वर्तते तत्र प्रथमा एव कारिका अस्ति दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतो दृष्टे सा पार्था चैन्ने कान्तात्यन्ततो भावात्।
तत्र दुःखत्रयस्य निरूपणं कृतम् अस्ति। दुःखत्रयं नाम आध्यात्मिकम्, आधिभौतिकम्, आधिदैविकम्। आध्यात्मिकं दुःखमपि द्विविधं भवति, शारीरं मानसं च। वातपित्त कफ श्लेष्मा वैषम्यनिमित्तं यद् दुःखं भवति तद् शारीरं भवति। काम क्रोध लोभ मोह भय ईर्षा विषादनिमित्तं यद् दुःखं भवति तद् मानसं दुःखं भवति। इतर सर्प पशु सरीसृप इत्यादि भूतविशेषैः प्राप्तं यद् दुःखम् अस्ति तद् दुःखं भवति आदिभौतिकं दुःखं। किंच यक्ष राक्षस पिशाच देवता निमित्तं यद् दुःखं प्राप्तं भवति तद् दुःखं भवति आधिदैविकम्। एवं रूपेण एतद् यत् त्रिविधं दुःखम् अस्ति एतस्य त्रिविधस्य दुःखस्य ऐकान्तिक निवृत्तिः आत्यन्तिक निवृत्तिश्च सांख्यदर्शनस्य प्रयोजनम् अस्ति। अतः एतस्य दुःखस्य ऐकान्तिक आत्यन्तिकी निवृत्तिः कथं भवति तर्हि सांख्यदर्शनं वदति प्रकृतिपुरुषयोः विवेकज्ञानेन। तर्हि प्रकृतिपुरुषयोः विवेकज्ञानं कथं भवति तर्हि प्रकृतिपुरुषयोः विवेकज्ञानं पञ्चविंशतितत्त्वानां यथार्थज्ञानेन भवति। तत्र एवम् उच्यते सांख्यदर्शने पञ्चविंशतितत्त्वानि स्वीकृतानि सन्ति येषां विवेकज्ञानेन दुःखत्रयस्य ऐकान्तिकात्यन्तिकी निवृत्तिः भवति। एतानि यानि पञ्चविंशतितत्त्वानि सन्ति तानि संक्षेपतः अस्माभिः चतुर्धा विभक्तुं शक्यन्ते। प्रथमः विभागः वर्तते मूलप्रकृतिः, द्वितीयः विभागः वर्तते प्रकृतिविकृतिः, तृतीयः विभागः केवलविकृतिः, चतुर्थः विभागः वर्तते अप्रकृतिविकृतिश्चेति। यथा उक्तं सांख्यकारिकायां मूलप्रकृतिर्विकृतिर्महदाद्याः प्रकृतिविकृतयः सप्त, षोडशकस्तु विकारो न प्रकृतिर्न विकृतिः पुरुषः। एतेषां पञ्चविंशतितत्त्वानाम् अस्माभिः समासतः अयं चतुर्धा विभागः कृतः वर्तते। तदस्माभिः किञ्चित् एवम् इतोपि स्पष्टतया ज्ञातुं शक्यते यत् प्रथमः यः विभागः वर्तते सः वर्तते अस्माकं प्रकृति नाम मूलप्रकृतिः। मूलप्रकृतिः एका वर्तते, है न? तस्याः मूलप्रकृतेः अपरं नाम प्रधानम् अथवा अव्यक्तं वर्तते। द्वितीयः विभागः वर्तते प्रकृतिविकृतिः नाम प्रकृतिविकृतिः। अयं यः विभागः वर्तते तत्र सप्ततत्त्वानि अन्तर्भवन्ति। कानि तानि सप्ततत्त्वानि? एकं महत्, एकः अहङ्कारः, पञ्च तन्मात्राणि शब्द स्पर्श रूप रस गन्धाः इति पञ्चतन्मात्राणि। एवं रूपेण इमानि सप्ततत्त्वानि प्रकृतिविकृतिविभागः इति उच्यते। नाम इमानि सप्ततत्त्वानि प्रकृतयः अपि वर्तन्ते विकृतयः अपि वर्तन्ते, अर्थात् कारणानि अपि वर्तन्ते कार्याणि अपि वर्तन्ते। तृतीयः विभागः वर्तते विकारः। विकारो नाम विकृतिः। अतः विकृतिषु के अंतर्भवन्ति तर्हि एवम् उच्यते षोडशकस्तु विकारः नाम षोडशतत्त्वानि विकृतिगणे अंतर्भवन्ति। कानि तानि? एकं मनः, पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि, पञ्च महाभूतानि। इमानि षोडशतत्त्वानि केवलं विकृतयः वर्तन्ते नाम केवलं कार्याणि वर्तन्ते। एतेभ्यः षोडशतत्त्वेभ्यः पुनः नूतनानि तत्त्वानि न जायन्ते। अन्तिमः यः विभागः वर्तते सः वर्तते अप्रकृतिविकृतिः नाम अनुभयरूपः। सः वर्तते पुरुषः। पुरुषः न प्रकृतिः वर्तते न च विकृतिः वर्तते। अयमेव पुरुषः सांख्यदर्शने क्वचित् ज्ञः इति पदेन अपि व्यपदिश्यते। अतः प्रकृतिः इत्युक्ते व्यक्ततत्त्वानां कारणं, विकृतिः इत्युक्ते कार्यम्, अविकृतिः नाम न कस्यापि कार्यम्। एवं रूपेण इमानि पञ्चविंशतितत्त्वानि सांख्यदर्शने स्वीकृतानि वर्तन्ते। तर्हि एतेषां पञ्चविंशतितत्त्वानां ज्ञानं कथं भवति? तर्हि सांख्यदर्शने एतेषां पञ्चविंशतितत्त्वानां ज्ञानाय
त्रिविधं प्रमाणं स्वीकृतं वर्तते। सांख्यदर्शने त्रिविधं प्रमाणं किमस्ति? प्रत्यक्षम्, अनुमानं, शब्दश्च। यथा उक्तं सांख्यकारिकायां दृष्टमनुमानम् आप्तवचनं च सर्वप्रमाणसिद्धत्वात् त्रिविधं प्रमाणम् इष्टं प्रमेय सिद्धिः प्रमाणाद्धि। एतद् त्रिविधं यत् प्रमाणमस्ति एतेन त्रिविधप्रमाणेन पञ्चविंशतितत्त्वानां ज्ञानं भवितुम् अर्हति। अतः त्रिविधमेव प्रमाणं सांख्यदर्शने स्वीक्रियते। एतद् अतिरिक्तानां प्रमाणानाम् एतेषु उक्तेषु त्रिषु प्रमाणेषु अन्तर्भावः कर्तुं शक्यते इति सांख्यदर्शनस्य सिद्धान्तः वर्तते। इदानीं वयं सांख्यदर्शनस्य कार्यकारणभावसम्बन्धविषये किञ्चित् पश्यामः। कारणात् कार्यस्य उत्पत्तिः भवति, किन्तु कारणात् यदा कार्यस्य उत्पत्तिः भवति तर्हि कार्यस्य उत्पत्तेः प्राक् कारणस्य स्वरूपं कीदृशं वर्तते। किञ्च उत्पत्तेः प्राक् नाम कारणात् कार्यस्य उत्पत्तेः प्राक् उत्पद्यमानं यत् कार्यं वर्तते तत् कार्यं स्वकारणे भवति अथवा न भवति इति विषये विभिन्नेषु दर्शनेषु बहवः वादाः प्रचलिताः वर्तन्ते। तत्र संक्षेपतः वादचतुष्टयम् अस्माभिः अत्र संक्षेपतः विचार्यते। तत्र प्रथममस्ति बौद्धमतं। बौद्धमतम् एवं वदति यत् असतः सत् उत्पद्यते, नाम असतः नाम अभावात् सत् नाम भावरूपं कार्यम् उत्पद्यते। अतः तेषां यत् मतं वर्तते तदस्ति अभाववादः। नाम यदा कारणस्य अभावः भवति तस्मात् अभावात् कार्यस्य उत्पत्तिः भवति इति तेषां सिद्धान्तः वर्तते। द्वितीयः वादः वर्तते वेदान्तस्य विवर्तवादः। कः अस्ति अर्थः विवर्तवादस्य? तर्हि वेदान्तिनः वदन्ति यत् सतः ब्रह्मणः सकाशात् कार्यस्य उत्पत्तिः वस्तुतः न भवति, केवलं प्रतीयते। नाम कार्यं यदस्ति तद् विवर्तरूपम् अस्ति। यथा शुक्तिकायां रजतं विवर्तरूपम् अस्ति अथवा रज्जौ सर्पः विवर्तरूपः वर्तते। तद्वदेव सतः ब्रह्मणः सकाशात् उत्पद्यमानं कार्यं विवर्तरूपम् अस्ति, न वस्तु सत् इति एतेषां वेदान्तीनां मतं वर्तते। तृतीयं मतं वर्तते न्यायदर्शनस्य। न्यायदर्शनं किं वदति? सतः परमाणुभ्यः असत् नाम अनित्यस्य कार्यस्य उत्पत्तिः भवति। एतेषां नैयायिकानाम् अयं यः वादः वर्तते सः असत्कार्यवादः इति उच्यते। अन्तिमः वादः वर्तते सांख्यदर्शनस्य, यस्य विचारः अस्माभिः क्रियते। सांख्यदर्शनं कार्यकारणभावसम्बन्धविषये एवं वदति यत् सतः नाम प्रधानात्, सतः प्रधानात् सतः कार्यस्य उत्पत्तिः भवति। अर्थात् कार्यम् उत्पत्तेः अनन्तरं तु सत् अस्ति इत्यत्र नास्ति संशयः, किन्तु कार्यस्य उत्पत्तेः पूर्वमपि तत् कार्यं स्वकारणे सत् रूपेण अस्ति इति यः वादः वर्तते सांख्यदर्शनस्य, अयं वादः उच्यते सत्कार्यवादः। अमुं सत्कार्यवादं साधयितुं सांख्यकारिकायाम् एका कारिका वर्तते, अत्यन्तं प्रसिद्धा कारिका वर्तते। तस्यां कारिकायां सत्कार्यवादं साधयितुं पञ्चयुक्तयः प्रदर्शिताः सन्ति। तद्वयम् ईषद् पश्यामः। असदकरणादुपादानग्रहणात् सर्वसम्भवाभावात् शक्तस्य शक्यकरणात् कारणभावात् च सत्कार्यम्। अत्र अस्यां कारिकायां पञ्चयुक्तयः प्रदर्शिताः सन्ति। असद् अकरणात्, उपादानग्रहणात्, सर्वसम्भवाभावात्, शक्तस्य शक्यकरणात्,
कारणभावात् इति पञ्चयुक्तयः प्रदर्शिताः सन्ति। अमीभिः पञ्चयुक्तिभिः कार्यम् उत्पत्तेः प्रागपि स्वकारणे सद्रूपेण तिष्ठति इति सिद्ध्यति। अतः उत्पत्तेः प्राक् कार्यं स्वकारणे सत् अस्ति इति अयं वादः वर्तते कार्यकारणभावविषये सांख्यदर्शनस्य, यदस्माभिः अत्र समासतः विवेचितः वर्तते। अतः एवं रूपेण सत्कार्यवादः सांख्यदर्शने प्रतिपादितः वर्तते। ततः परं वयं सांख्यदर्शनानुसारं गुणानां स्वरूपं पश्यामः। सांख्यदर्शने या प्रकृतिः स्वीकृता वर्तते नित्यतत्त्वरूपेण, सा प्रकृतिः त्रिगुणात्मिका वर्तते। नाम प्रकृतौ त्रयो गुणाः भवन्ति। केते त्रयो गुणाः? सत्वं, रजः, तमः। एतेषां त्रयाणां गुणानां स्वरूपं किम् अस्ति, एतेषां प्रयोजनं किम् अस्ति, एतेषां गुणानां लक्षणं किम् अस्ति, एतद् विषये अत्यन्तं सरलतया सांख्यकारिकायां श्रीमद्भिः ईश्वर कृष्णैः एवं प्रत्यपादि यत् प्रीत्यप्रीति विषादात्मकाः प्रकाशप्रवृत्ति नियमार्थाः अन्योन्याभिभवाश्रय जनन मिथुन वृत्तयश्च गुणाः। नाम एते गुणाः सत्वं, रजः, तमः, एते गुणाः क्रमशः प्रीत्यात्मकाः, अप्रीत्यात्मकाः, विषादात्मकाश्च वर्तन्ते। नाम सत्वगुणः प्रीत्यात्मकः सुखस्वरूपः वर्तते, रजोगुणः अप्रीत्यात्मकः दुःखस्वरूपः वर्तते, तमोगुणः विषादात्मकः नाम मोहात्मकः वर्तते। सत्वगुणः प्रकाशकं वर्तते, ज्ञानं कारयति, रजोगुणः प्रवर्तकं वर्तते, प्रवृत्तिं कारयति, तमोगुणः नियामकं वर्तते, अतः तत्र नियमनं करोति। एवमेव सत्वगुणः अत्यन्तं लघु भवति, रजोगुणः उपष्टम्भकं भवति नाम चञ्चलं भवति, तमोगुणः गुरु आवरणकं च भवति। एवं रूपेण सांख्यदर्शने त्रिगुणात्मिकायाः प्रकृतेः निरूपणावसरे अमीषां त्रयाणां गुणानां विचारः कृतः वर्तते। ततः परं वयं विचारयामः यत् सांख्यदर्शने अस्य सर्गस्य उत्पत्तिः कथं भवति, कश्च अस्य सर्गस्य उत्पत्तिहेतुः। तर्हि सांख्यदर्शने एवम् उच्यते यत् प्रकृतिपुरुषयोः संयोगः एव अस्य सर्गस्य कारणं वर्तते। यथोक्तं सांख्यकारिकायां पुरुषस्य दर्शनार्थं कैवल्यार्थं तथा प्रधानस्य पंग्वन्द्वद् उभयोरपि संयोगस्तत्कृतः सर्गः। नाम तत्र प्रकृतिपुरुषयोः द्वयोः अपि तत्त्वयोः काचिद् अपेक्षा वर्तते। पुरुषस्य दर्शनार्थं कैवल्यार्थं तथा प्रधानस्य, नाम यत् पुरुषतत्त्वं वर्तते तद् पुरुषतत्त्वं कैवल्यार्थं मोक्षार्थं प्रकृतितत्त्वम् अपेक्षते। प्रकृतितत्त्वमपि पुरुषस्य दर्शनार्थं प्रवृत्ता भवति। एवं रूपेण उभयोः अपि अपेक्षा वर्तते परस्परं। यतोहि भिन्नपदार्थानां संयोगः कामपि अपेक्षां विना न भवति। अत्र प्रकृतिपुरुषयोः भिन्नतत्त्वयोः अपेक्षा वर्तते परस्परं। पुरुषस्य अपेक्षा वर्तते कैवल्यं, प्रकृतेः अपेक्षा वर्तते दर्शनम्। अतः तस्माद् उभयोः संयोगः भवति। तयोः संयोगेन इयं महदादिलक्षणभूता या सृष्टिः वर्तते सा सृष्टिः अत्र उत्पद्यते। इदानीं सांख्यदर्शने एतद् विचारणीयं वर्तते यत् प्रकृतिः या वर्तते सा प्रकृतिः क्रियाशक्तिसम्पन्ना भवति। नाम प्रकृतिः त्रिगुणात्मिका वर्तते, तस्मात् तत्र क्रियाशक्तिः वर्तते, किन्तु सांख्यदर्शने इयं प्रकृतिः अचेतना अस्ति इति स्वीकृतम् अस्ति। अतः प्रकृतौ दृक्शक्तिः नास्ति। अतः किमर्थं दृक्शक्तिः नास्ति? अचेतनत्वात्। अतः प्रकृतिः अन्धवत् वर्तते।
सांख्यदर्शने पुरुषः यः स्वीकृतः वर्तते सः पुष्करपलाशवत् निर्लेपः स्वीकृतः वर्तते, नाम निष्क्रियः वर्तते। अतः निष्क्रियत्वात् अस्मिन् पुरुषे दृक्शक्ति तु वर्तते, यतोहि पुरुषः चेतनः वर्तते सांख्यदर्शने, किन्तु पुरुषे क्रियाशक्तिः नास्ति। अतः अनयोः परस्परम अपेक्षा अस्ति, यतोहि सा पुरुषतत्त्वे दृक्शक्तिः अस्ति परं क्रियाशक्तिः नास्ति, प्रकृतौ च दृक्शक्तिः नास्ति परं क्रियाशक्तिः वर्तते। अतः उभयोः संयोगः भवति। कथं संयोगः भवति तर्हि अत्र एकम् उदाहरणं दीयते। पङ्गुः यथा भवति तस्य पङ्गुजनस्य केनचन अंधपुरुषेण सह यथा संयोगः भवति। यः पङ्गुः भवति सः द्रष्टुं शक्नोति किन्तु कुत्रापि गन्तुं न शक्नोति, क्रियां कर्तुं न शक्नोति। यः अंधः भवति सः द्रष्टुं न शक्नोति किन्तु क्रियां कर्तुं शक्नोति। यदि द्वयोः एवं परस्परम् आकाङ्क्षा वर्तते, कुत्रापि गन्तव्यम् इति यदि किमपि प्रयोजनम् अस्ति तर्हि द्वयोः परस्परं संयोगः भवति। यः अंधः भवति सः अंधः पङ्गुं स्वस्कन्धे आरोहति। अतः एवं रूपेण यदा द्वयोः पङ्गवन्द्वद् उभयोः यदा प्रकृतिपुरुषयोः एवं संयोगः भवति तेन च संयोगेन इयं सृष्टिः उत्पद्यते। इदानीं पश्यामः यत् सांख्यदर्शने इयं सृष्टिः या उत्पद्यते तस्याः सृष्टेः क्रमः कः वर्तते। तर्हि एवम् उच्यते, प्रकृतिपुरुषयोः संयोगेन प्रकृतौ ये त्रयः गुणाः वर्तन्ते तेषु त्रिषु गुणेषु विक्षोभः भवति। तेन सर्वादौ महत्तत्त्वस्य नाम बुद्धितत्त्वस्य उत्पत्तिः भवति। बुद्धितत्त्वात् अहङ्कारस्य उत्पत्तिः भवति। तस्माद् अहङ्कारात् षोडश तत्त्वानाम् उत्पत्तिः भवति। तत्र 11 इन्द्रियाणाम् उत्पत्तिः भवति, 5 ज्ञानेन्द्रियाणि, 5 कर्मेन्द्रियाणि, 1 मनः। अपि च तस्मादेव अहङ्कारात् तामस अहङ्कारात् 5 तन्मात्राणाम् उत्पत्तिः भवति। तेभ्यः 5 तन्मात्रेभ्यः पुनः 5 महाभूतानाम् उत्पत्तिः भवति। एवं रूपेण अत्र सांख्यदर्शने प्रकृतिपुरुषयोः संयोगात् अमीषां 23 तत्त्वानाम् उत्पत्तिः भवति। यदस्माकं महदादिलक्षणभूतः अयं यः प्रपञ्चः वर्तते, संसारः वर्तते, एतस्य संसारस्य उत्पत्तिः भवति। एवं रूपेण सांख्यदर्शने तत्र सृष्टिप्रक्रिया प्रतिपादिता वर्तते। पुनः अयं यः सर्गः वर्तते सः सर्गः सांख्यदर्शने द्विविधः वर्तते। एकः भूतसर्गः वर्तते, एकः भावसर्गः अपि तत्र वर्तते। एतत् सर्वं प्रतिपाद्य ततः परं वयम् अत्र अन्ते एवं विचारयामः यत् सांख्यदर्शनरीत्या कैवल्यप्राप्तिः मोक्षप्राप्तिः कथं भवति। तर्हि सांख्यदर्शनस्य सिद्धान्तः वर्तते यत् मोक्षो नाम दुःखत्रयस्य आत्यन्तिकी एकान्तिकी निवृत्तिः एव मोक्षः वर्तते। नाम दुःखत्रयस्य आध्यात्मिक आधिभौतिक आधिदैविक इति दुःखत्रयस्य आत्यन्तिकी एकान्तिकी च निवृत्तिरेव मोक्षः वर्तते। अपि च सांख्यदर्शनस्य अयमपि सिद्धान्तः वर्तते यत् अयं यः बन्धः मोक्षश्च वस्तुतः पुरुषे न भवति। नाम पुरुषः न बध्नाति वा न पुरुषः मुच्यते। अयं बन्धः मोक्षश्च वस्तुतः प्रकृतौ एव भवति, किन्तु एतस्य बन्धस्य मोक्षस्य च पुरुषे उपचारः भवति। यथा उक्तं सांख्यकारिकायां यत् रूपैः सप्तभिरेव तु बध्नात्यात्मनात्मना प्रकृतिः इति सांख्यकारिकायाम् उक्तं वर्तते। यत् वस्तुतः पुरुषः तु पुष्करपलाशवत् निर्लेपः वर्तते। पुरुषस्य न बन्धनं भवति न वा मोक्षः भवति, किन्तु यावत्पर्यन्तं प्रकृतिपुरुषयोः विवेकज्ञानं न भवति तावत्पर्यन्तं वस्तुतः अयं पुरुषः मुक्तः एव वर्तते, बन्धने नास्ति, तथापि सः
बन्धने प्रतीयते। अयं मुक्तः अस्ति तथापि सः बन्धः अथवा बद्धः इत्येव प्रतीयते। तर्हि एतस्य नाम प्रतीतस्य बद्धपुरुषस्य मोक्षः कथं भवति? तर्हि सांख्यदर्शने एवं तत्र उक्तं वर्तते यत् व्यक्ताव्यक्तज्ञतत्त्वानां नाम ज्ञानावस्थायां सम्यक् ज्ञानावस्थायां पुरुषः प्रकृतेः भिन्नतया प्रेक्षकवद् उदासीनः तिष्ठति। यदा व्यक्ताव्यक्तज्ञतत्त्वानां नाम त्रयोविंशति व्यक्ततत्त्वानाम् एकस्य अव्यक्ततत्त्वस्य एकस्य च पुरुषतत्त्वस्य क्रमशः यदा ज्ञानं भवति, सम्यक् ज्ञानं भवति, प्रकृतिपुरुषयोः विवेकज्ञानं भवति, तदा इयं प्रकृतिः पुरुषाद् भिन्ना अस्ति इति यदा सम्यक् ज्ञानम् उदेति, तदा दुःखत्रयस्य ऐकान्तिकी आत्यन्तिकी च निवृत्तिः भवति। तदा अयं यः पुरुषः वर्तते सः प्रकृतेः सकाशात् प्रेक्षकवद् भिन्नतया उदासीनः एव तिष्ठति। यथा सांख्यकारिकायामपि उक्तं वर्तते यत् एवं तत्त्वाभ्यासात् नास्मि न मे नाहमित्यपरिशेषम् अविपर्याद् विशुद्धं केवलम् उत्पद्यते ज्ञानम्। एतादृशं यदा विशुद्धं ज्ञानम् उत्पद्यते प्रकृतिपुरुषयोः, तदा अयं यः पुरुषः वर्तते सः मुक्तः भवति। मोक्षस्य अवस्थायाम् इयं या प्रकृतिः वर्तते सा प्रकृतिः नर्तकीवत् स्वचरितं पुरुषाय न दर्शयति। यतोहि सांख्यदर्शनं द्वैतदर्शनमस्ति। मोक्षावस्थायामपि सांख्यदर्शने तत्त्वद्वयं तु तिष्ठति एव, पुरुषः प्रकृति च। किन्तु यः पुरुषः प्रकृतेः स्वरूपं ज्ञातवान् नाम यथार्थज्ञानं कृतवान्, तस्मै पुरुषाय इयं या प्रकृतिः वर्तते सा स्वचरितं पुनः न दर्शयति, नाम तं पुरुषं प्रति पुनः प्रवृत्ता न भवति। सः पुरुषः सर्वदा मुक्तः एव तिष्ठति। एवं रूपेण सांख्यदर्शनानुसारं प्रकृतिपुरुषयोः विवेकज्ञानम् अयं पुरुषः कैवल्यं प्राप्नोति। यथा उक्तं सांख्यकारिकायां प्राप्ते शरीरभेदे चरितार्थत्वात् प्रधानविनिवृत्तौ ऐकान्तिकमात्यन्तिकम् उभयं कैवल्यम् आप्नोति इति। एवं रूपेण अस्माभिः अस्मिन् पाठे शास्त्रपरिचयप्रकल्पे अस्माभिः सांख्यदर्शनस्य समासतः परिचयः प्राप्तः वर्तते। भवद्भिः सर्वैः अस्य परिचयस्य आस्वादनं कृतं वर्तते। तदर्थम् अहं सर्वेभ्यः नमो वाक्पुरस्सरं धन्यवादान् विज्ञापयामि। सर्वेभ्यो नमो नमः। जय सोमनाथ।